माणिक्यवीणामुपलायन्दीं मदालसा मञ्चूलवाग्विलासा माहेन्द्रनीलद्युतिकोमलाङ्गी मातृकन्या मनसा स्मरामि चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमाराकशोणि पुण्ठेषु पाशाङ्कुश हस्ते नमस्ते जगते श्याम मातङ्गीमदशानि कटाक्षयतुकल्याणि कथं भवनवासिनि जय मातङ्गतने जय नीलोत्पलद्युते जय सङ्गीतरसिके जयनीहा शुकप्रिये जय जननी सुधा समुद्रान्द हृद्यं मणिवीवसारूड बिलवाडवी मध्यकल्पद्रुमाकल्प कादन्दकालदारवासप्रिये कृतीवासप्रिये सर्वलोकप्रिये सादरअर्द्धसंगीतसंभावना संप्रमालोले खा बद्धचूले सनाथत्रिके सानुमत्पत्रिके शेखरी भूतसीतांशुरेखा मयूखा वलिबद्धसुस्निग्धनीणकश्रेणि शृङ्गारिते लोकसम्भाविते कामलीनाधनुस्सन्निप बोलतापुष्प सन्दोहसन्देहलो वाक्सुधासे चारुघोरोचनापङ्गकेलीमाखिरामे सुरामेरमे प्रोलसद्वालिका मौक्तिकाश्रेणिका चन्द्रिकामण्डलोदासि लावण्यदण्डस्थलन्यस्त कस्तूरिकापत्ररेखा समुद्बोध सौरभ्यसम्भ्रान्त मृङ्गाङ्गनागीत सान्द्री भवन्मन्द्रतन्त्रीश्वरे सुस्वरे भास्वरे वल्लकीवादन प्रक्रियालोलताळीदला भद्र ताडङ्गभूषाविशेषार्मिते सिद्धसम्मानिते दिव्यहाला मदोद्वेल हेनालसचक्षुरान्दोलन श्रीसमाक्षिप्तकर्णैकनीलोल्फले श्यामले पूरिताशेष लोकाभिवाञ्चाफले निर्मले श्रीफले स्वेदबिन्दुलसत्फालावण्यनिष्यन्त सर्वमन्त्रात्मिके काणिके मुग्धमन्दस्मितोदारवक्त्रोलकापूरबिण्डोत्करे ज्ञानमुद्राकरे सर्वसंवत्करे पत्मभास्वकरे श्रीकरे। कुंदकुष्पध्युदिस्निद्धतन्दावली। निर्मलालोल कल्लोल सम्मेलनस्मेरशोनाद्वरे। चारुवेनादरे। पक्वविन्बादरे। सुलणित न्द्रोदयोर्णवाविर्भवत् कम्बुबिम्बोगभृत्कन्धरे सत्कला मन्दिरे मन्धरे दिव्यरत्नप्रभाबन्धुरचन्नहारादिभूषा समुद्योदमानानवद्याङ्गशोभे शुभे रत्नकेयूरश्मिडा पल्लव प्रोलसद्दोलताराजिते योगिविपूजिते विश्वदिङ्मण्डलव्याभिमाणिक्यतेजस्फुरत्कङ्कणालङ्कृते विभ्रमालङ्कृते साधुविसत्कृते वासरारम्भवेला समुजृम्भमाणारविन्द प्रतिद्वन्द्विपाणिद्वये सन्ततो द्वद्वये द्वये दिव्यरत्नोमिकादि स्तोम सन्ध्यायमानाहुलीपल्लवोद्यन्न केन्दु प्रभामण्डले सन्नधाखण्डले चित्प्रभामण्डले प्रौढसत्कुण्डले तारकाराजिनीकाश हारावली स्मेरचारुस्तनाभोग न्मध्यवल् वलिच्छेदीसमुल्लासन्दर्शिताकार सौन्दर्यकरे वल्लगीभृत्करे किङ्करश्रीकरे हेमकुम्भोपमोत्तुङ्गभक्षोजवारावनं त्रिलोकावनम्रे, त्रिलोकावनं नाभी लसद्वृत्तगम्भीरनाभीसरस्तीर शैवालशङ्काकरश्यामरो मावलीभूषणे मञ्जुसम्भाषणे चारु शिञ्जकडीसूत्र निर्भत्सितानं दिव्यरत्नाम्भरे दिव्यरत्नाम्बरे पद्मराभोल्लसिन्मेखलाभास्वर चन्द्रिकाशीतले विकसितनव किं शुकाताम्पृदिव्यां शुगच्छन्नचारोरुशोभापराहोद शुका सिन्दूरशोणायमानेन्द्रमातङ्ग हस्तागिले श्यामले कोमलसिद्धलीलोल्पलोल्पादितानङ्गीरसङ्गाकरोद जङ्घालदे चारुणी नागदे नम्रदिक्पालसीमन्दिनीकुन्द स्निग्धनीलप्रभापुञ्जसञ्जात दुर्वाङ्कुराशङ्क सारङ्गसंयो करिं कन्नकेन्दुज्ज्वले प्रोज्ज्वले निर्मले वेशल तोयेश वाणीश कीनाश दयितेश यक्षेश वायोग्निकोडीरमाणिक्य सङ्कृष्टबालातबोद्धामलाक्षारसारुण्यतारुण्यलक्ष्मी गृहीतान्द्रिपत्मे स्वपत्मे सुरुचिरनवरत्नपीठस्थिते सुस्थिते रक्तपद्मासने रिक्तसिंहासने सङ्घपद्मद्वयोपाश्रिते विश्रुते तत्र विघ्नेशदुर्गावडुक्षेत्रपालीयुते मत्तमादङ्गकन्यासमूहान्विते मञ्जुलामेन गाद्यङ्घनामानिते भैरवैरष्टविर्वेष्टिते देवि वामादिभिः शक्तिभिः सेविते धात्री लक्ष्म्यादिशक्तिष्टैकसम्यते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धाङ्गनामण्डलैरक्षिते पञ्चबाणात्मिके पञ्चबाणेन नित्या च सम्भाव्यते प्रेतिभाजा वसन्देन च नन्दिते भक्तिभाजां परं श्रेय्यसे कल्पसे योगिनां मानसे द्योतसे ब्राजसे, मोजसे व्राजसे गीतविद्याविनोदादि कृष्णेन कृष्णेन सम्पूज्यसे भक्तिमच्छेदसा वेदसा स्तूयसे विश्वहृद्येन वाद्येन विद्याधरेर्गीयसे श्रवणहरणदक्षिणक्वाणया वीणया किन्नरैर्गेयसे यक्षगन्धर्वसिद्धाङ्गना मण्डलैरक्षसे सर्वसौभाग्यवाञ्चावधीभिर्वदूभिः सुराणां समाराध्यसे सर्वविद्यां विशेषात्मकं चाडुकाधासमुच्चारणं कण्ठमूलोल्लसद्वर्णराजित्रयं तुण्डशोपादिदूरीभवत् किं शुकं लालयन्ती परिक्रीडसे पाणिपद्मद्वये क्षमालामक्स् पाणिगीं ज्ञानसारात्मकं पुस्तकं चापरेणाङ्गुशं पाशमाभिभ्रतीयेन सञ्जित्यसे चेतसा तस्य वक्त्रान्तरात् गद्यपध्यात्मिका भारती निस्सरे येन वा यावकाभाकृतिर्भावसे तस्य वश्या भवन्ति स्त्रियः पुरुषाः येन वा सो सोऽपि लक्ष्मीसहस्रैः परिक्रीडते किं न कोमलं चन्द्रचूडान्वितं तावकं ध्यायतः तस्य लीलासरो वारिनी तस्य केळीवनं नन्दनं तस्य भद्रासनं भूदलं तस्य गीतेवता किं करे तस्य चाज्ञाकरी श्री सर्वतीर्थात्मिके सर्वतन्त्रात्मिके सर्वमन्त्रात्मिके सर्वयन्त्रात्मिके सर्वचक्रात्मिके सर्वशक्त्यात्मिके सर्व सर्वतत्वात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्ववर्णात्मिके तत्वात्मिके सर्व सर्वदीक्षात्मिके सर्वसर्वात्मिके सर्वके सर्वरूपे जगन्मातृके पाहि मां पाहि मां देवी मां देवी तुभ्यं नमो देवी तुभ्यं नमो देवी तुभ्यं तीर्थात्मिके सर्वतंत्रात्मिके सर्वमंत्रात्मिके सर्वयंत्रात्मिके सर्वचक्रात्मिके सर्वशक्त्यात्मिके सर्वपीढ़ात्मिके सर्वतत्वात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्ववर्णात्मिके सर्वशब्दात्मिके सर्व विश्व सर्वसर्वात्मिके सर्वगे सर्व जगन्मात्रके जगन्मातृके पाहि माम पाहि माम देवी माम देवी तुभ्यं नमो देवी तुभ्यं नमो देवी मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी श्यामलाये नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च चा, न्यूनानि चातिरिक्तानि शवस्व परमेश्वरी, शावस्व परमेश्वरी। क्षमस्व परमेश्वरी <sighs>